श्रीगायत्री मन्त्रकवचं। नारद उवाच स्वामिन् सर्वजगन्नाथ संशयोऽस्ति मम प्रभो ततु षष्टिकालाभिज्ञ पातकाद्योगविध्वर मुच्यते केन पुण्येन ब्रह्मरूपः कथं भवेत् देहश्च देवतारूपो मन्त्ररूपो विशेषतः कर्म तच्चोतुमिच्छामि न्यासं च विधिपूर्वकं रुचिच्छन्दो दैवं च ध्यानं च विधिवद्विभो। श्रीनारायण उवाच असत्येकं परमं गुह्यं गायत्री कवचं तथा पठनाद्वारणात् मर्त्यं सर्वपापैः प्रमुच्यते सर्वान् कामान् आप्नोति देवी रूपश्च जायते। गायत्री कवचस्यास्य ब्रह्मा विष्णुमहेश्वरः ऋषयो ऋग्यजुः सामातर्वश्चन्द्रासि नारद ब्रह्मरूपा देवतोक्ता गायत्री परमा कला तद्वीजं भर्ग इत्येषा शक्तिरुक्ता मनीषिभिः कीलकं च देह प्रोक्तं मोक्षार्थे विनियोजनं चतुर्भिर्हृदयं प्रोक्तं त्रिभिर्वर्णैः शिरः स्मृतं चतुर्भिः स्यात् चिह्ना पश्चात् त्रिभिस्तु कवचं स्मृतं चतुर्भिर्नेत्रमुद्दिष्टं चतुर्भिः स्यात् दस्रकम् अत ध्यानं प्रवक्ष्यामि साधकाभीष्टदायकं मुक्ता विद्रुम महेमानिलधवलच्छायैर्मुखैः श्रीक्षणैर्युक्तामिन्दुनि बद्धरत्रमुकुटां तत्त्वार्थवर्णात्मिकां गायत्रीं वरदा भयाङ्कुशकशां शुभ्रं कपालं गुणं शङ्गं चक्रमतारविन्दुयुगलं हस्तैर्वहन्तीं भजे। गायत्री पूर्वतः पातु सावित्री पातु दक्षिणे ब्रह्मसन्ध्या तु मे पश्चादुत्तरायां सरस्वती पार्वती मे दिशं रक्षेत् पावकी जलशायिनी यातु दानी दिशं रक्षेदातु दानभयङ्करी पावमानी दिशं रक्षेत् पवमानविलासिनी दिशं रौद्रीं च मे पातु रुद्राणी रुद्ररूपिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् ददस्था दैष्णवी तथा एवं दश दिशो रक्षे सर्वाङ्गं भुवनेश्वरी तत्पादं पातु मे पादौ जङ्गे मे सवितु पदं वरेण्यं कटिदेशे तु नाभिं भर्गस्तथैव च देवस्य मे तद्हृदयं धीमहीति च गल्लयोः धियं पदं च मे नेत्रे यः पदं मे ललाटकं न पातु मे पदं मूर्ध्नि शिखायां मे प्रचोदयात् तत्पदं पातु मूर्धानां सकारः पातु बालकं चक्षुषी तु विकारार्णस्तु कारस्तु कपोलयोः नासापुटं वकारार्णो रेकारस्तु मुखे तथा निकार ऊर्ध्वमोष्ठं तु यकारस्व धरोष्टकम् अस्या मध्ये बकारार्णो गोकारश्चुबिके तथा देकारः कण्ठदेशोच्च वकारः स्कन्ददेशकं स्यकारो दक्षिणं हस्तं दीकारो वामहस्तकं मकारो हृदयं रक्षेद्विकार उदरे तथा दिकारे नाभिदेशे तु योकारास्तु कटिं तथा गुह्यं रक्षतु योकार ऊरुद्धि नोः पदाक्षरं प्रकारो जानुनि रक्षोच्चोकारो जङ्गदेशकं दकारं गुल्फदेशे तु यकारः पदयुग्मकं तकार व्यञ्जनं चैवं सर्वाङ्गं मे सदावतु इदं तु कवचं दिव्यं बाधाशतविघ्नाशनं चतुष्षष्टिकलाविद्यादायकं मोक्षकारकं मुच्यते सर्वपापेभ्यः परं ब्रह्मादिगच्छति पठनाच्वनाद्वापि गोसहस्रफलं भवेत् इति श्रीदेवी भगवती महापुराणे द्वादशस्कन्धे श्रीगायत्री मन्त्रकवचं नाम तृतीयोऽध्यायः।